सिन्दूरारुणविग्रहाम् त्रिनयनाम् माणिक्यमौलिस्फुरत्तारानायकशेखराम् स्मितमुखीमापीनवक्षोरुहाम् पाणिभ्यामणिपूर्णरत्नचषकम् रक्तोत्पलम् बिभ्रतीम् सौम्याम् रत्नघटस्थरक्तचरणाम् ध्यायेत् परामम्बिकाम्। अरुणाम् करुणातरङ्गिताक्षीम् धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिभिरावृताम् मयूखैरहमित्येव विभावये भवानीम्। ध्यायेत् पद्मासनस्थाम् विकसितवदनाम् पद्मपत्रायताक्षीम् हेमाभाम् पीतवस्त्राम् करकलितलसद्धेम पद्माम् वराङ्गीम् सर्वालङ्कारयुक्ताम् सततमभयदाम् भक्तनम्राम् भवानीम् श्रीविद्याम् शान्तमूर्तिम् सकलसुरनुताम् सर्वसम्पत्प्रदात्रीम् सकुङ्कुमविलेपनामलिकचुम्बिकस्तूरिका।